नमस्कार मित्राणि शुभसन्ध्या। OSSTT 20-21 ये खलु विद्यार्थिनः सन्ति तेषां कृते अद्यतनसत्रम् अत्यन्तं महत्त्वपूर्णम् अस्ति। सत्रेऽस्मिन् वयं चर्चां कुर्मः संस्कृतशिक्षणस्य प्रथम अन्वतेः तृतीयभागः भाषाशिक्षणस्य कौशलानां सम्पर्के। पुनश्च अद्य वयं केवलं श्रवणकौशलविषये अपि विस्तृतरूपेण अपि चर्चामपि कुर्मः। प्रारम्भं कुर्मः, जानीमः। ततः पूर्वं यदि भवन्तः सीटेट् निमित्तं सिद्धतां कुर्वन्ति तर्हि भवन्तः प्रत्यहं सायं 6:00 8:00पर्यन्तं भवन्तः अस्माकं चैनल्तः ओडिया पुनश्च संस्कृतविषयान् पठितुम् अर्हन्ति। इतः पूर्वं वयम् OSSTT सिलेबस्तः संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं महत्त्वं विषये वीडियों कृतवन्तः। पुनश्च माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वविषये अपि पाठितवन्तः। अतः यदि भवन्तः एतद्द्वयं न दृष्टवन्तः, उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति। सत्रेऽस्मिन् वयं चर्चां कुर्मः संस्कृतशिक्षायाः सुगमं कौशलं पुनश्च श्रवणकौशलसम्पर्के विस्तृतरूपेण चर्चा। मनोवैज्ञानिकानां मतानुसारं ये खलु शिशवः भवन्ति ते प्रतिदिनं 45 भागं केवलं शृण्वन्ति। केवलं शिशवः इति न, प्रत्येकः जनः अपि 45 भागं केवलं प्रत्येकदिनस्य 45 भागं केवलं शृणोति। अनन्तरं 35 भागं सः वदति। तदनन्तरं 25 ये खलु भागः अस्ति तत्र कश्चन पठति अथवा कश्चन लिखति। अतः एतद् मनोवैज्ञानिकानां मतानुसारं सर्वाधिक बलं मनुष्यस्य कुत्र गच्छति? श्रवणक्षेत्रे। यः जनः अत्यधिकं शृणोति तस्य स्मरणशक्तिः अपि तथैव वर्धनं भवति। अतः भाषाशिक्षणाय अपि श्रवणकौशलम् अत्यन्तं महत्त्वपूर्णं भवति। अस्माकं भाषाशिक्षणे 4 कौशलानि भवन्ति। ते च वर्तन्ते श्रवणं, भाषणं, पठनं पुनश्च अस्ति लेखनं। श्रवणात् प्रयोगं प्रति एव शिक्षणम् इति उच्यते। अर्थात् यद् वयं शृणुमः तदेव यदि वयं प्रयोगे कुर्मः अथवा प्रयोगं कुर्मः तस्य, तर्हि वयं वक्तुं शक्नुमः अस्माकं शिक्षणम् अभवत् इति। अर्थात् वयम् एकं वाक्यं श्रुतवन्तः, तस्य प्रयोगं यदा वयं कुर्मः अस्माकं जीवने तदा एव तस्य शिक्षणम् अभवत् इति वयं जानीमः। उदाहरणरूपेण यदि वयम् अध्ययनं कृतवन्तः, उपरि इति शब्दं प्रयुज्य एकं वाक्यं, तर्हि तद् वाक्यं यदि वयम् उपरि इति शब्दं यदि वयम् अस्माकं जीवने अपि व्यवहारं कुर्मः तर्हि अस्माकं शिक्षणं सफलं जातम् इति वयं जानीमः। शिक्षणकौशलं विषये यदि चर्चां कुर्मः तर्हि शिक्षणकौशलं प्रायतः द्विविधं भवति। एकं भवति मौखिकम्, अन्यम् एकं भवति लिखितं। तत्रापि विषयग्रहणमपि तत्रापि शिक्षणमपि इतोपि भागद्वयं भवति। तत्र एकं भवति ग्रहणात्मकः पुनश्च अस्ति अभिव्यक्त्यात्मकः। ग्रहणकौशले किं किं भवति? श्रवणं भवति, अपरम् एकं भवति पठनम्। अर्थात् ग्रहणम् अर्थात् विषयग्रहणं वयं कथं कुर्मः? नाम भाषणं श्रुत्वा अथवा कस्यचित् वाणीं श्रुत्वा अस्माकं विषयज्ञानं भवति अथवा विषयग्रहणं भवति। अन्यथा पुस्तकादि पत्रिकादि पठित्वा वयं विषयान् ग्रहीतुं शक्नुमः। अनन्तरम् अस्ति अभिव्यक्ति अर्थात् प्रकाशनं। वयं यत् किमपि पठितवन्तः अथवा अस्माकं मनसि यत् किमपि अस्ति तद् यदा वयं परिप्रकाशनं कुर्मः तदेव भवति अभिव्यक्ति। अभिव्यक्तिनिमित्तम् अपि कौशलद्वयं। प्रथमं भवति भाषणं, द्वितीयम् अस्ति लेखनं। भाषणद्वारा अथवा वचनद्वारा वयम् अस्माकं मनोभावं प्रकाशनं कुर्मः, अथवा लेखनं कृत्वा लिखित्वा एव वयम् अस्माकं मनसि यत् किमपि अस्ति तद् प्रकाशनं कुर्मः एव। इदानीं पश्यन्तु, भाषाशिक्षणं मुख्यतः द्विविधं भवति। एकं तु भवति लिखितम्, अन्यम् एकं भवति मौखिकं। लिखितभाषा का भवति? पठनं भवति लिखितभाषा, पुनश्च लेखनमपि लिखितभाषारूपेण भवति। किन्तु मौखिकभाषा श्रवणं, भाषणं। यद् भवन्तः इदानीं स्वस्य स्क्रीन् मध्ये पश्यन्ति तद् भवति लिखितभाषा, किन्तु यद् भवन्तः शृण्वन्ति कर्णाभ्यां तद् भवति मौखिकभाषा। भाषा कथम् ऊर्ध्वगतिं प्रति गच्छति? यदा वयं प्रारम्भिकसोपाने बालानां कृते किं कुर्मः? विषयान् श्रावयामः। द्वितीयसोपाने तेषां कृते वदामः, वक्तुं सुयोगं दद्मः, तदा तस्य इतोपि किञ्चित् वर्धनं भवति। तदनन्तरं तृतीयसोपाने वयं पुस्तकादि पठितुं वदामः। चतुर्थसोपाने लेखितुं वदामः। तर्हि एव कस्यचित् भाषाविकासः भवति।
उदाहरणरूपेण भवन्तः द्रष्टुं पारयन्ति मातृभाषा। वयं मातृभाषां प्रारम्भिकसमये परिवेशे भवतु गृहे भवतु प्रारम्भिकसमये श्रुतवन्तः, अतः श्रवणकौशलस्य विकासः अस्माकम् अभवत् एव। द्वितीयसोपाने वयं किं कृतवन्तः, उक्तवन्तः। माता पिता एतत् सर्वं वयं श्रुतवन्तः प्रारम्भिककौशले, द्वितीयकौशले वयं भाषणे उक्तवन्तः, अतः इतोपि किञ्चित् अस्माकं ज्ञानवर्धनम् अभवत् एव। तृतीयसोपाने वयं यत्किमपि श्रुतवन्तः तद् सर्वं वयं पठितवन्तः, अर्थात् अ आ इत्यादि सर्वम्, अथवा माता पिता एतत् सर्वं पुस्तकात् वयं पठितवन्तः। चतुर्थसोपाने लेखनकार्यम् अस्माकं प्रारब्धम्, अतः अस्माकं मातृभाषा ज्ञानं वर्धनम् अभवत्। किन्तु इङ्ग्राजीभाषां पश्यन्तु, इदानीं तु विद्यालयस्तरे प्रथमकक्षातः एव इङ्ग्रजीभाषा भवति, किन्तु जनाः इङ्ग्रजीभाषां वक्तुं न समर्थाः भवन्ति। तस्य कारणं किम् अस्ति, न अधोगतिं प्रति किमर्थम् आगच्छति। प्रारम्भिकसमये वयं किं कुर्मः, लेखनं कुर्मः इङ्ग्रजीभाषया। द्वितीयसोपाने वयं पुस्तकं पठामः, तृतीयसोपाने वदामः, चतुर्थसोपाने वयं शृणुमः, अतः अस्माकम् आङ्ग्लभाषा अधोगतिं प्रति आगच्छति। अस्तु, इदानीम् अग्रे पश्यामः। भाषाशिक्षणस्य प्रथमं कौशलम् अथवा प्रारम्भिककौशलं श्रवणकौशलसम्पर्के सम्प्रति चर्चां वयं कुर्मः। कर्णाभ्यां ध्वनिग्रहणं श्रवणम् इति उच्यते, अर्थात् वयं कर्णद्वारा यत्किमपि शृणुमः तदेव श्रवणम् अस्ति। यतोहि हस्तद्वारा तु वयं किमपि न श्रोतुं पारयामः, श्रवण इन्द्रियं भवति एव कर्णद्वयम्, अतः कर्णाभ्यां वयं यत्किमपि शृणुमः तदेव भवति श्रवणम् इति। भाषाशिक्षणस्य प्राथमिककौशलम् अथवा प्रारम्भिककौशलं भवति, अत्रापि संशयः नास्ति। श्रवणात् परम् अर्थ अवबोधात्मिका शक्तिः जायते। वयं यत्किमपि शृणुमः तत् श्रवणात् परं वयं तस्य अर्थं यदि जानीमः, पुनश्च तस्य अर्थं यदि वयं ज्ञातवन्तः, तेन किं भवति, अर्थ अवबोधात्मिका शक्तिः अस्माकं किं भवति, वृद्धिः अपि भवति। अर्थ अवबोधात्मिका शक्तिः अर्थात् शब्दस्य अर्थं वयं कथं जानीमः, श्रवणात् परं यदि कमपि शब्दं वयं यदि श्रुतवन्तः तेन अस्माकं सामान्य अर्थ अवबोधात्मक शक्तिः अधिकं भवति। अर्थात् एकं नूतनं वस्तु अस्ति, नूतनद्रव्यम् अस्ति, तस्य नाम इत्यादि वयं न जानीमः, किन्तु यदि तस्य नाम यदि वयं शृणुमः तर्हि वयं ज्ञातुं पारयामः, अच्छा एतत् द्रव्यमासीत् इति। अर्थ अवबोधस्य बाधकः श्रोता वक्ता च। अर्थबोधकं कः करोति, नाम श्रोता करोति, पुनश्च वक्ता अपि करोति। तत्र बाधकः अपि उभयो अपि भवतः एव। अग्रे पश्यामः। श्रवणकार्यं प्रदूषणेन अध्यापनं मूल्याङ्कनं च न्यूनं भवति। यतोहि प्रारम्भिकसमये एव अहम् उक्तवान्, एकः जनः दिवसे 45% किं करोति, केवलं शृणोति। यदि तस्य श्रवणक्षेत्रे यदि किं भवति, प्रदूषणं भवति, बाधा भवति, अथवा सः सम्यक् रूपेण यदि श्रोतुं यदि न पारयति तर्हि तस्य किं भवति, अध्यापन अर्थात् विषयपठने अपि समस्या भवति, मूल्याङ्कने अपि समस्या भवति। अतः सम्यक् रूपेण यदि वयं शृणुमः तर्हि अस्माकं ज्ञानवर्धनमेव भवति। हिन्दीभाषायाम् अपि एका उक्तिः अस्ति, बोलने से पहले ठीक से सुन लो। अतः वयं ज्ञातुं पारयामः भाषाशिक्षणाय श्रवणकौशलस्य महत्त्वं कियत् अस्ति। इदानीं श्रवणकौशलस्य विकासस्य लक्ष्यं किम् अस्ति सामान्यरूपेण पश्यामः, पुनश्च श्रवणकौशलस्य कानि कानि साधनानि सन्ति अपि पश्यामः। छात्राणां श्रवणकौशलस्य विकासं कथं भवति, गुरुमुखात् सः किमपि शृणोति, परिवारसदस्यानां समीपात् अपि बहु किमपि श्रुत्वापि तस्य श्रवणकौशलस्य विकासं भवति। आकाशवाणीतः अपि शृणोति, दूरवाणीतः अपि शृणोति, ध्वनिमुद्रणयन्त्रात् अपि शृणोति, ध्वनिविस्तारकयन्त्रात् अपि शृणोति। आकाशवाणी इत्युक्ते रेडियो भवति। गुरुमुखात् वयं शृणुमः इत्युक्ते प्रारम्भिकसमये शिक्षकानां मुखात् शृणुमः, परिवारसदस्याः सन्ति तेषां मुखात् अपि वयं श्रुत्वा किमपि जानीमः। आकाशवाणी रेडियो मध्ये प्रातःकाले भवन्तः 7 वादने श्रोतुं पारयन्ति, संस्कृतवार्ता आगच्छति, तेन अपि अस्माकं संस्कृतज्ञानं वर्धनं भवति। दूरवाणीतः अपि वयं इदानीं यथा पश्यामः शृणुमः अपि यूट्यूब्तः, तदपि श्रवणकौशलस्य विकासं भवति। एतानि कानिचन अस्माकं साधनानि भवन्ति श्रवणकौशलस्य विकासाय। लक्ष्यं किम् अस्ति श्रवणकौशलस्य विकासस्य लक्ष्यत्रयं प्रायः अत्र उल्लिखितः अस्ति। ह्रस्व दीर्घ प्लुतवर्णानाम् उच्चारणं यथा सम्यक् रूपेण भविष्यत् तदर्थं।
अर्थात यदि सम्यक् रूपेण वयं शृणुमः तेन किं भवति, वयम् अग्रिमकाले अपि सम्यक् रूपेण अपि वदिष्यामः, अभिव्यक्तिमपि कुर्मः। यदि स्वयं यदि वयं ह्रस्व दीर्घ प्लुतवर्णानाम् उच्चारणज्ञानम् अस्माकम् एव यदि न भवति तर्हि कथं वयं छात्रान् पाठयामः अथवा छात्रान् वदामः। अतः ह्रस्व दीर्घ प्लुतवर्णानां सम्यक् रूपेण उच्चारणं कथं छात्राणां भविष्यति, तदर्थम् एकं लक्ष्यं भवति श्रवणकौशलस्य विकासः। अल्पप्राण महाप्राणवर्णयोः प्रभेद ज्ञानाय अपि श्रवणकौशलस्य विकासः आवश्यकः अस्ति। सा त्रयं वयं जानीमः, तालव्यस्य दन्त्यस्य मूर्धन्यस्य, अर्थात् सा त्रयस्य अपि ज्ञानाय उच्चारणाय अपि श्रवणकौशलस्य विकासं करणीयं। महर्षि जैमिन्यः मीमांसादर्शने एकं वाक्यम् उक्तवान्, श्रोत्रग्रहणे हि लोके शब्दप्रसिद्धः। यदि वयं श्रवणकौशलविषये चर्चां कुर्मः तर्हि श्रवणकौशलं भवति द्विविधम्। एकं भवति सामान्यश्रवणम्, अन्यमेकं भवति चयनात्मकश्रवणम् इति। अतः पश्यामः, सामान्यश्रवणम् इत्युक्ते किं? कक्षायां स्वल्पस्मरणशक्तिसम्पन्नः छात्रः शिक्षकस्य मुखनिःसृतवाणीं वारं वारं श्रुत्वा सम्यक् ज्ञानं प्राप्नोति। सामान्यश्रवणम् इत्युक्ते कक्षाकाले शिक्षकः यदि किमपि वदति, उदाहरणं न विषयं यदा वदति तदा तद् केवलं छात्रः शृणोति, श्रुत्वा केचन मुख्य अंशान् एव स्वस्य मनसि स्थापयति, स्मरणशक्तिमध्ये स्थापयति, तदेव भवति सामान्यश्रवणम्। सामान्यश्रवणम् अपि पञ्चविधं भवति: पर्याप्तश्रवणं, शान्तचित्तश्रवणम्, एकाग्रश्रवणम्, अनौपचारिकश्रवणं, बाधाहीनश्रवणम्। पश्यामः प्रत्येकस्मिन् श्रवणविषये किं किम् उल्लिखितः अस्ति। पर्याप्तश्रवणम्, एकं विषयं वारं वारं श्रवणम्, अर्थात् कश्चन कष्टविषयः वर्तते, शिक्षकः यद् वदति सः विषयः अस्माकं स्मरणे न भवति, अतः तद् विषयं वयं किं कुर्मः, वारं वारं पृच्छामः, वारं वारं तदेव शृणुमः, अतः तदेव भवति पर्याप्तश्रवणम्। एकं विषयं वारं वारं श्रवणं पर्याप्तश्रवणम् इति वक्तुं पारयामः। शान्तचित्तश्रवणे छात्रः स्थिरमनसि यदि एकं विषयं पठति तर्हि तत्र अनबोध्य विषयः अवबोध्य इति अभवत्, अत्र अनबोध्य विषयः अपि बोधगम्य भवति। उदाहरणरूपेण वयं द्रष्टुं पारयामः, केचन जनाः यदा रेलयाने गच्छन्ति अथवा बस् याने गच्छन्ति तत्र बहु कोलाहलः भवति, तस्मिन् कोलाहले अपि ते किं कुर्वन्ति, एकं पुस्तकं स्वीकृत्य पठन्ति। कथं ते पठन्ति? तेषां मनः तस्मिन् काले शान्तः भवति, शान्तचित्तेन एव ते तं विषयं पठन्ति। तथैव वयमपि यदि शान्तचित्तेन कमपि विषयं पठामः तर्हि अनबोध्य विषयः, अर्थात् यद् विषयं वयं अस्माकं मनसि न आगच्छति, यस्य विषयस्य बोधनम् अस्माकं न भवति, तादृशविषयः अपि बोधगम्यः भवति। तथैव एकाग्रश्रवणं, परवर्तिश्रवणम् अस्ति एकाग्रश्रवणं। पुनरेकवारं शान्तचित्तश्रवणविषये स्पष्टतां करोमि। तथैव यदा तत्तु पठनसन्दर्भे गच्छति, किन्तु यदि शिक्षकः यदि पाठयति तस्मिन् काले यदि वयम् अस्माकं मनः स्थिरं कृत्वा यदि तं विषयं पठामः शृणुमः, तेन अपि अस्माकं भाषा अवबोधभाषा ग्रहणं भवति अथवा बोधगम्यपि भवति। एकाग्रश्रवणं, शिक्षकम् अभितः उपविश्य इन्द्रियान् एकीकृत्य एव यत् श्रवणं भवति तदेव भवति एकाग्रश्रवणं। वयं द्रष्टुं पारयामः, केचन बालाः भवन्ति स्वस्य इन्द्रियान् एकीकृत्य एव कक्षायाम् उपविशन्ति, ते अनन्तरमेव शृण्वन्ति। इन्द्रियाणाम् एकीकृत्य यत् श्रवणं भवति तदेव एकाग्रश्रवणम् इति वयं वक्तुं पारयामः। अर्थात् स्थानं कीदृशम् अपि भवतु, तस्मिन् क्षेत्रे यदि वयम् अस्माकम् इन्द्रियान् एकाकीकृत्य यदि शृणुमः, यथा केषुचित् स्थानेषु किं भवति, यथा रेलयाने अथवा बस् याने कश्चन आत्मीयः अपि दूरे अपि अस्ति, स यदा किमपि वदति तद् कदाचित् अन्य कश्चन श्रोतुं न पारयति, किन्तु तस्य ध्वनिः अस्माकं समीपे आगच्छति। तस्य कारणं किं भवति? एकाग्रश्रवणम्, अस्माकम् इन्द्रिय तत्र एव अस्ति, अतः वयं तादृशं भाषां श्रोतुम् अपि पारयामः। कदाचित् एवमपि भवति, जनाः दूरवाण्या अपि स्वस्य मित्रैः साकमपि वार्तालापं कुर्वन्ति, अत्यन्त धीरस्वरेण वार्तालापं कुर्वन्ति, केवलं तादृशं ध्वनिं केवलं सा एव अथवा सः एव श्रोतुं पारयति, अन्ये अपि न पारयन्ति। अतः तत् तादृशं श्रवणं किं भवति? एकाग्रश्रवणम् एव भवति। अनन्तरम् अस्ति अनौपचारिकश्रवणं भवति विषयबहिर्भूत किन्तु पाठ्यसन्दर्भे।
अर्थात् शिक्षकः किं करोति पाठनकाले कदाचित् एकं द्वयम् उदाहरणं वदति। यथा इदानीम् अहम् उक्तवान् एकाग्रश्रवणविषये, यथा एकाग्रश्रवणे यथा लवर्स् वार्तालापं कुर्वन्ति, तस्मिन् काले स्वस्य मित्रमपि समीपे यः उपविशति सः अपि श्रोतुं न पारयति। अतः तादृशं श्रवणम् एकाग्रश्रवणम् इति उदाहरणम् अहं दत्तवान्। किन्तु अयं विषयः श्रवणसन्दर्भे एव न आसीत्, विषयसन्दर्भे न आसीत्, किन्तु पाठ्यसन्दर्भे आसीत्। अतः केचन एतदपि स्वस्य स्मरणे स्थापितवन्तः। अतः किं भवति, विषयबहिर्भूतं, किन्तु यदि पाठ्यसन्दर्भसम्बन्धीय भवति तादृशश्रवणम् अनौपचारिकश्रवणं भवति। परवर्तिसमये अस्ति बाधाहीनश्रवणम्, अर्थात् शब्दप्रदूषणस्थाने उपविश्य पठनम् अथवा श्रवणम्। बाधाहीनश्रवणम् इत्युक्ते किं भवति, शब्दप्रदूषणं यत्र न भवति। वयं पश्यामः केषुचित् विद्यालयेषु शिक्षणं कुत्र भवति, सम्पूर्ण अध्यापकप्रकोष्ठस्य समीपे, अथवा केचन विश्वविद्यालयाः अपि सन्ति मार्गस्य समीपे एव भवन्ति। येन किं भवति, तत्र शब्दप्रदूषणं भवति, येन शिक्षादानकाले बाधा सृष्टिः भवति। अतः बाधाहीनश्रवणेन किं भवति, वयम् अधिकं विषयम् अधिककालपर्यन्तं स्वस्य समीपे स्थापयितुं शक्नुमः। बाधाहीनस्थाने एव किं भवति, शान्तचित्तः भवति, पुनश्च एकाग्रता अपि आगच्छति। अतः शब्दप्रदूषणस्थाने अपि वयं यदि स्थित्वा अस्माकं पाठनकार्यं चालयामः, तस्मिन् स्थाने अपि बालकानां श्रवणशक्तिः अपि वृद्धिः अपि भवति। इदानीम् अनन्तरं चयनात्मकश्रवणविषये पश्यामः। सामान्यश्रवणं, चयनात्मकश्रवणं द्वयमासीत्। इदानीं चयनात्मकश्रवणविषये चर्चां कुर्मः। पाठनकाले शिक्षकः मुखनिसृत काञ्चन अंशान् छात्राः ग्रहणं कुर्वन्ति। यथा उदाहरणं कथः, अनौपचारिकश्रवणं एव अस्ति। किमस्ति, यदा शिक्षकः पाठयति तस्मिन् काले केचन विषयाः किं भवन्ति, मुखनिसृत केचन उदाहरणानि भवन्ति, अथवा काचित् कथा भवति। तादृशम् अंशम् अपि छात्रः किं करोति, ग्रहणं करोति। सम्पूर्णविषयः भिन्नः अस्ति, किन्तु तस्मात् अपि एकम् अंशं स्वस्य जीवनेषु अपि ग्रहणं करोति। कदाचित् तादृशः अंशः अपि परीक्षा उपयोगी अपि न भवति, किन्तु अनेन छात्राणां किं भवति, साधारणज्ञानस्य अपि वृद्धिः अपि भवति। चयनात्मकश्रवणम् अपि पञ्चभागेषु विभक्तः सन्ति। एकं भवति समस्यामूलक, नूतनशब्दग्रहण, संरचनात्मकपदः, व्याकरणरूपः, सन्दर्भवाक्यः। प्रत्येकस्मिन् सन्दर्भे चर्चां कुर्मः एकवारं। प्रारम्भिकसमये अस्ति समस्यामूलकं। किं भवति, अत्र केचन अंशः छात्राणां कृते अत्यन्तं कष्टसाध्यम् अथवा समस्यामूलकं भवति। एतादृशान् विषयान् पाठनकाले छात्रः मनयोगपूर्वकं शृणोति। छात्रः जानाति एव, कदाचित् काचित् कविता, कश्चन पद्यम् अत्यन्तं दुष्करं भवति। तस्मिन् काले छात्रः किं करोति, समस्या तत्र बहु कठिनाः शब्दाः सन्ति, बहवः कठिनाः शब्दाः सन्ति। अतः तस्मिन् काले छात्रः एकाग्र मनं स्थिरीकृत्वा एव तं विषयं शृणोति। समस्यात्मक अंशान् अपि सः ज्ञातुम् अपि पारयति। परवर्ती कौशलमस्ति नूतन शब्दग्रहणम्। अत्र नूतसः अभवत् एव न स्थाने। नूतनशब्दग्रहणं वयं पश्यामः, यदा लघुबालाः भवन्ति अथवा प्राथमिकस्तरे ये खलु कष्टशब्दाः आगच्छन्ति, तेषां समाधानं माध्यमिकस्तरे भवति, उच्चमाध्यमिकस्तरे भवति। किन्तु उच्चमाध्यमिक अथवा माध्यमिकस्तरे ये कठिनशब्दाः आगच्छन्ति तेषाम् अर्थं ज्ञातुं सः किं करोति, अत्यधिकं प्रयासं करोति। तदेव भवति नूतनशब्दग्रहणम् इति। परवर्ती बिन्दुः अस्ति संरचनात्मकपद। प्रारम्भिकसमये किं भवति, कठिनशब्दानाम् अर्थं छात्रः न जानाति। यथा एकः शब्दः अस्ति बारी इति। बारी इति शब्दस्य अर्थं बालकाः प्राथमिकस्तरे न जानन्ति। अतः ते किं कुर्वन्ति, यदा माध्यमिकस्तरं प्रति आगच्छति तस्मिन् काले कदाचित् ते तस्य अर्थं ज्ञातुं पारयन्ति। यदि कश्चन तस्य अर्थं न जानाति, तस्य प्रारम्भिकसमये सः किं करोति, वाक्ये बारी इति शब्दस्य प्रयोगः कुत्र अभवत् इति सः एकवारं पश्यति। सः पश्यति आकाशात् बारी पतति। अत्र क्षम्यताम्, अत्र बारी हर्षैः भवति, दीर्घैः मया कृता एव। बारी इति शब्दस्य सः किं करोति, वाक्ये प्रयोगं कृत्वा पश्यति। बारी इति अर्थात् जलम् इति सः अनन्तरं जानाति। आकाशात् बारी पतति, बारी अर्थात् जलम् इति सः स्वयं जानाति। अनन्तरं तस्य किं करोति, रचनात्मक स्वयमपि तस्य प्रयोगं वाक्येषु अपि करोति। परवर्ती बिन्दुः अस्ति व्याकरणरूपः। प्रारम्भिकसमये किं भवति, व्याकरणविषये सः ध्यानं न ददाति।
छात्राः अपि शिक्षकाः अपि प्रारम्भिकसमये व्याकरणविषये ध्यानं न प्रयच्छन्ति। केवलम् एकमेव अकारान्तपुल्लिङ्गशब्दमेव ते दर्शयन्ति, रामः शब्दः। अनन्तरं ते वदन्ति रामशब्देवत एव अन्यशब्दाः अपि वृक्षः, पर्वतः एते शब्दाः भविष्यन्ति। अनन्तरं ते किं कुर्वन्ति, व्याकरणरूप एकं शब्दम् आधृत्य एव अन्येषां शब्दानाम् अपि प्रयोगं कुर्वन्ति। परवर्ती बिन्दुः अस्ति सन्दर्भवाक्यं। विषयम् आलोचना समये शिक्षकः किं करोति, श्लोकान् वदति अथवा सुभाषितानि वदति। एतानि सः किं करोति, एते सर्वे विषययुक्तः भवन्ति एव, एतान् सः शृणोति। श्रवणात् परं तान् श्रुत्वा छात्रः स्वजीवने आचरति। द्रष्टुं सन्दर्भवाक्यं, सन्दर्भ अर्थात् विषयान्तर्गत कश्चन वाक्यं रूढी भवति, लोकवाणी भवति उत्कलभाषया। एतान् कदाचित् शिक्षकाः पाठनसमये वदन्ति एव, तान् श्रुत्वा छात्राः तं सर्वं स्वजीवने आचरन्ति। तदैव भवति सन्दर्भवाक्यम् इति। इदानीं पश्यामः कस्मिन् स्तरे अस्माकं श्रवणकौशलं छात्राणां कथं विकसितं करणीयं, तस्मिन् विषये सामान्यरूपेण पश्यामः। प्राथमिकस्तरे छात्राणां श्रवणकौशलस्य विकासाय वयं शिशुगीतानि श्रावयितुं पारयामः, अभिनयगीतानि श्रावयितुं पारयामः, हास्यवीरकथा अपि श्रावयितुं वयं पारयामः। तथैव माध्यमिकस्तरे अनेन किं भवति, शिशुगीतानि छात्राः श्रोतुम् इच्छन्ति। मम माता इति गीतं छात्राः श्रोतुम् इच्छन्ति। एकः शृगालयगीतं छात्रः अभिनयरूपेण यदि पाठयामः, तेनापि छात्राणाम् आनन्दवर्धनं भवति। अतः प्राथमिकसमये छात्राणां श्रवणकौशलस्य विकासाय शिशुगीतानि, अभिनयगीतानि अत्यन्त आवश्यकमेव भवति एव। परवर्ती समये माध्यमिकस्तरे यदि वयं पश्यामः, शिक्षकः तत्र किं करोति, हास्यरतो उपेताः कथा श्रावयितुं शक्नोति। माध्यमिकस्तरे वयं गीतानि तथा श्रावयितुं न शक्नुमः। तस्मिन् स्थाने वयं करुणकथा, करुणवीरकथा, पञ्चतन्त्रस्य कथा भवतु अथवा कस्यचित् राज्यस्य कथा भवतु, वीरपुरुषाणां कथा भवतु, एतानि वयं श्रावयितुं शक्नुमः। अनेन छात्राः आग्रहान्विताः भूत्वा एव शृण्वन्ति। उद्देश्यं किम् अस्ति श्रवणकौशलविकासस्य? श्रवणकौशलविकासस्य उद्देश्यं भवति छात्राः सरलं शुद्धं च पुनश्च सरलशुद्धं संस्कृतं वक्तुं समर्थाः भवेयुः। प्रारम्भे एव अहम् उक्तवान्, श्रवणकौशलस्य मुख्यलक्ष्यम् अस्ति छात्रः स्वस्य अभिव्यक्तिं कथं प्रकटयिष्यति। यदि सः सम्यक् रूपेण वक्तुम् इच्छति तर्हि श्रवणकौशलस्य विकासः अनिवार्यः भवति एव। सरले शुद्धे च संस्कृते स्वीयान् विचारान् लेखितुं प्रभेयुः। सरलभाषया शुद्धरूपेण अपि स्वस्य विचारान् अपि सः लेखितुम् अपि प्रकटयितुम् अपि सः यथा प्रभेयुः। अतः लक्ष्यम् अस्माकम् उद्देश्य द्वयमेव एतत् मुख्यं भवति। छात्राणां मानसिकविकासः अपि भवति श्रवणकौशलद्वारा। छात्राः नूतनशब्दान् अर्थान् अपि जानन्ति, तेषां शब्दकोशस्य बुद्धिः अपि भवति। श्रवणकौशलस्य विकासद्वारा छात्राः नूतनशब्दान् जानन्ति, पुनश्च तेषां शब्दकोशस्य डिक्षनरी पवर् अपि वर्धनं भवति। शिक्षां प्रति तेषाम् आग्रहः वर्धते, तेषाम् उच्चारणे अपि स्वयं सामान्यरूपेण शनैः शुद्धताम् अपि आगच्छति। परवर्ती समये यदा तेषाम् एतेषु क्षेत्रेषु विकासः भवति, शब्दकोशस्य विकासः भवति, नूतनशब्दानाम् अर्थं ते जानन्ति, शिक्षां प्रति तेषां भाषां प्रति तेषां यदा आग्रहः आगच्छति, उच्चारणे यदा शुद्धता आगच्छति, अनन्तरं ते वादविवाद अर्थात् डिबेट् काम्पिटिशन् मध्ये भागग्रहणं कृत्वा स्वविचारान् तर्कान् अपि सम्यक् रूपेण प्रकटयितुम् अपि समर्थाः भवन्ति। अतः श्रवणकौशलस्य विकासस्य लक्ष्यं द्वयमेव। अभिव्यक्तिप्रकटनाय श्रवणकौशलस्य विकासः अत्यन्त आवश्यकः अस्ति। अर्थात् भाषणम् अथवा लेखनकौशलस्य विकासाय श्रवणकौशलम् अत्यन्तं महत्त्वपूर्णं भवति। इदानीं श्रवणकौशलसन्दर्भे केचन प्रश्नानां चर्चाम् अत्र कुर्मः। पुनश्च OSSTT पूर्वेषु वर्षेषु अपि ये खलु उत्तमप्रश्नाः आसन्, तेषां विषये अपि चर्चां कुर्मः। प्रथमः प्रश्नः अस्ति 2016 तमे वर्षे प्रश्नः आसीत्, 52 नम्बर् एव आसीत्। किं भाषणकौशलं न भवति? उच्चारणशिक्षणं, सम्भाषण अभ्यासः, भाषादक्षता, भाषाग्रहणीयता। चत्वारः विकल्पाः सन्ति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अयं प्रश्नः भाषणकौशलात् अस्ति, अतः श्रवणकौशलात् प्रश्नः नास्ति एव एतद्। अस्तु, तथापि उत्तरं जानीमः। उच्चारणशिक्षणम् इति क्षम्यताम्, अत्र सम्यक् उत्तरं भवति भावग्रहणीयता। शिक्षणं नास्ति, भावग्रहणीयता एव भवति।
परवर्ती प्रश्नं प्रति गच्छामः। सामान्यश्रवणस्य विभागे अन्तर्भूतम् एकाग्रश्रवणम्, अनन्तरमस्ति समस्यामूलकश्रवणं, सन्दर्भवाक्यश्रवणं, व्याकरणरूपश्रवणम्। अत्र सम्यक् एकाग्रश्रवणम् इति, एकाग्रश्रवणम् एव किं भवति, अत्र सामान्यश्रवणस्य अन्तर्भुक्तः एव भवति। परवर्ती प्रश्नं प्रति गच्छामः। अयं प्रश्नः अपि 2016 तमे वर्षे एव OSCT परीक्षा मध्ये एव आसीत् एव। प्रश्नः अस्ति अनौपचारिकश्रवणं किम्? विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धी, एकाग्रचित्तं, शब्दप्रदूषणं विना श्रवणं, पर्याप्तश्रवणं। सम्यक् उत्तरं प्रायतः सर्वे जानन्ति एव, तथापि एकवारम् अत्र अहं वदामि। विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धी भवति एव अनौपचारिकं श्रवणं। परवर्ती प्रश्नं प्रति गच्छामः। किं चयनात्मकश्रवणम् अन्तर्गतं भवति? अयं प्रश्नः अपि 2016 तमे वर्षे एव आसीत् एव। चयनात्मकश्रवणस्य अन्तर्गते कः भवति? नूतनशब्दग्रहणं, बहुवारं श्रवणं, शान्तचित्तश्रवणं, बाधाहीनश्रवणम्। अत्र सम्यक् उत्तरं भवति नूतनशब्दग्रहणम् एव। यतोहि बहुवारं श्रवणम् अथवा शान्तचित्तश्रवणम् एतत् सर्वम् आगच्छति तत्र एव सामान्यश्रवणमध्ये। परवर्ती प्रश्नं प्रति गच्छामः। एकं विषयं वारं श्रवणं डेस् इति उच्यते। एकं विषयं यदि वयं वारं शृणुमः तर्हि तद् भवति सामान्यश्रवणं। सामान्यश्रवणस्य एकः अंशः अस्ति, तत्र सम्यक् उत्तरं भवति पर्याप्तश्रवणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। एकाग्रश्रवणं डेस् श्रवणस्य अन्तर्भुक्तः भवति? पर्याप्तश्रवणं, शान्तचित्तश्रवणं, सामान्यश्रवणम् अथवा अनौपचारिकश्रवणं। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। एकाग्रश्रवणं भवति सामान्यश्रवणस्य एव अन्तर्भुक्तः एव भवति। परवर्ती विषयं प्रति गच्छामः, प्रश्नं प्रति गच्छामः। विषयबहिर्भूत किन्तु पाठ्यसम्बन्धीय एतादृशश्रवणं डेस् श्रवणम् इति उच्यते। विषयबहिर्भूत किन्तु यदि पाठ्यसम्बन्धीय भवति तर्हि तादृशं श्रवणम् अनौपचारिकश्रवणम् इति वयं वक्तुं पारयामः। परवर्ती प्रश्नं प्रति गच्छामः। परवर्ती प्रश्नः अस्ति शिशुगीतानि, अभिनयगीतानि, हास्यवीरकथा च कस्मिन् स्तरे पाठनीयम् अथवा कस्मिन् स्तरे श्रावणीयं? पाठनीयम् इति न, श्रावणीयम् इति वक्तुं पारयामः वयं छात्राणां कृते। उच्चमाध्यमिकस्तरे, प्राथमिकस्तरे बाल्यात् एव किमपि न। सम्यक् उत्तरं यदि वयं वदामः प्राथमिकस्तरे एव सम्यक् भवति। प्राथमिकस्तरे एव छात्राणां कृते शिशुगीतानि, अभिनयगीतानि, हास्यवीरकथाः इत्यादि छात्राणां कृते श्रावणीयम्। एते एव केचन अत्यन्तपरीक्षोपयोगिनः प्रश्नाः आसन्। आशा करोमि भवन्तः अपि सकुशलम् एतत् सर्वं